श्रीगुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। षडाननं कुङ्कुमरक्तवर्णं महामतिं दिव्यमयूरवाहनं रुद्रस्य सूनं सुरसैन्यनाथं गुहं सदा शरणमहं प्रपद्ये। मद्रपुरी संस्कृतमहाविद्यालयः, केन्द्रीय संस्कृतविश्वविद्यालयः नवदेहली इत्याभ्यां संस्थाभ्यां मिलित्वा प्रचाल्यमाना श्री स्कन्दपुराणवैशिष्ट्यम् इति विषयाधारिता राष्ट्रीयस्तर दिनद्वयव्यापिनी संस्कृतसङ्गोष्ठी। तत्र अद्य उपक्रमसमारोहे भागं ग्रहीतुं समुपस्थितेभ्यः समेभ्यः स्वागतं। तत्र अद्यतनकार्यक्रमस्य आध्यक्ष्यं वोढुं समागताः सन्ति, अस्मत्प्रार्थनाम् अङ्गीकृत्य समागताः सन्ति अस्मद्गुरवः छात्रहितैषिणः श्रीमन्तः डॉक्टर आर् त्यागराजन् महोदयाः। तानहं दीपप्रज्वालनेन कार्यक्रमस्य अस्य शुभारम्भं विधाय मञ्चे स्वीय आसनम् अलङ्कुर्वन्तु इति प्रार्थये। तथा अस्माकं प्राचार्यानपि सम्प्रार्थये। तदानीं वैदिकीं प्रार्थनां कर्तुम् आगच्छति अस्मत्कलाशालायाः छात्रः श्रीरामः। ॐ आशुष्यशाणो वृषभो न जिध्मो घना घनः क्षोभनश्चर्षणीनां संक्रन्दनो निमिष एकवीरः शतगोंसेन अजयत्साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्च्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं युधो नर इषुहस्तेन वृष्णा स इषुहस्तैः स निषङ्गभिर्वशी सग्स्रष्टा स युध इन्द्रो गणेन सगोसृष्टदित्सोमपाबाहुषध्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीजारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् छेनाः प्रमृणो जुधा जयन्नस्माकमेद्धवितारथानां गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोदसा इमगोंसजाता अनुवीरयध्वमिन्द्रगोंसखायो नुसगोरभद्धं बलविज्ञायस्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित्। हरिः ओम्। कलाशाला गीतं गातुम् आगच्छति कुमारी मेधा। श्याम वन्दे कलाशालाम् अहं मे वन्दे कलाशालाम् शालां विशालां संस्कृतशालां विशालां सुसंस्कृतशालां विशालाम् अहं मे वन्दे कलाशालाम् अहं मे वन्दे कलाशालाम् कृष्णस्वामिकृतारम्भां शुभारम्भां वदान्य कृष्णस्वामिकृतारम्भां शुभारम्भां सनातनधर्मशास्त्रसंवर्धिनीं धीवर्धिनीं जननीम् अहं मे वन्दे कलाशालाम् अहं मे वन्दे कलाशालाम् श्रुतिशतसम्मतवीणापाणि वाणी स्वरूपां
गैर्वाणी स्वरूपां श्रुतिशतसम्मतवीणापाणि वाणी स्वरूपां गैर्वाणी स्वरूपां सुललितसुमधुरसुन्दरसुस्वर वचनाराधितां कविवचनाराधितां जननीं वन्दे कलाशालाम् अहं मे वन्दे कलाशालाम् चन्द्रमौलियतिपद्धतिपूतां परिपूतां जगद्गुरुचन्द्रमौलियतिपद्धतिपूतां परिपूतां पण्डितच्छात्रसङ्घसुयशो महितां हितां ताम् अहं मे वन्दे कलाशालाम् अहं मे वन्दे कलाशालाम् अहं मे वन्दे अहं मे वन्दे अहं मे वन्दे धन्यवादाः। इदानीं समागतान् अध्यक्षवर्यान् अन्यांश्च समुपस्थितान् विदुषः स्वीय मधुरवचोभिः सत्कर्तुं स्वागतभाषणेन सत्कर्तुम् अस्माकं प्राचार्यान् सम्प्रार्थये। श्री गुरुभ्यो नमः। अद्य श्री स्कंदपुराण वैशिष्ट्यम् इति विषयम् आदाय अद्य प्रभृति दिनद्वयपर्यन्तं सदः प्रचाल्यते। तदर्थं ये आगताः सन्ति विशिष्टातिथयः विद्वांसः प्रोफेसर डॉक्टर त्यागराजन् महोदयाः तेषां कृते स्वागतं सुस्वागतम् इति निवेदयामि। तदनन्तरम् अत्र ये समुपस्थिताः सन्ति अन्ये विद्वांसः अस्माकं महाविद्यालयस्य प्राध्यापकाः अन्ये च छात्राः अस्मिन् सदसि पत्रं प्रस्तोतुम् इतर महाविद्यालयेभ्यः आगताः डॉक्टर त्यागराजन् प्रभृतयः अस्माकं छात्राश्च तेषां समेषां कृते स्वागतं निवेद्य किञ्चिदिव एतत् सदः अधिकृत्य वक्तुं प्रयते। वयं सर्वेपि जानीमः अस्माकं महाविद्यालयस्य प्रचालकसमितिः अस्ति। श्री वी कृष्णस्वामी अय्यर संस्कृत एजुकेशन ट्रस्ट इति तदेव मूलभूतं विद्यते। तदनन्तरं तद्वारा अयं महाविद्यालयः प्रचाल्यते। आदर्श संस्कृत महाविद्यालय स्कीम इति तदधीनतया अयं महाविद्यालयः अस्माकं प्रचाल्यते। तत्र स्कीम मध्ये बहु परिवर्तनानि अभिवृद्ध्युन्मुखानि परिवर्तनानि कृतानि तेषु निर्देष्टव्यविषयाः बहवः सन्ति। तत्र बहोः कालात् प्रायः 2015 इति चिन्तये तत्कालादारभ्य प्रतिवर्षम् एतादृश सेमिनार् प्रचालनार्थम् अनुदानं दीयते प्रतिवर्षं। तत्र किं कारणम् इत्युक्ते अस्माकं महाविद्यालयसदृश संस्थानेषु ये अध्यापकाः सन्ति प्राध्यापकाः सन्ति अन्ये वा शोधच्छात्राः सन्ति तेषां स्वकीय उन्नत्यै तत्र PhD विषये वा भवतु पदोन्नतिविषये वा भवतु स्वकीय उन्नत्यै एतादृश सेमिनार् इत्यादिषु पत्रप्रस्तुतिः कर्तव्या। इतर संस्थानैः यत् सेमिनार् इत्यादिकं प्रचाल्यते तत्र अस्माकं पत्रं प्रस्तुतुं प्रायः अवकाशः अस्माभिः न लभ्यते। तत्र बहूनि कारणानि। यत्र संस्कृतविषये सेमिनार् प्रचाल्यते तत्तावत् सुदूरम् अस्माकं संस्थानापेक्षया दूरदेशे प्रचाल्यते अथवा अस्माकं विषयः एव नैव भवेत्।
यदि कदाचित् प्रचाल्यते तर्हि आङ्ग्लभाषामाध्यमेन एव पत्रप्रस्तुतिः कर्तव्या इति तादृशस्थितिं दूरीकर्तुमेव प्रति आदर्शसंस्कृतमहाविद्यालये एव यदि एतादृश सेमिनार् प्रचाल्यते तत्र तत्र विद्यमान संस्कृतछात्राणां शोधछात्राणाम् अध्यापकानां च पत्रप्रस्तुत्यर्थम् अवकाशः लभ्यते इति कृत्वा एव तदा प्रप्रथमं TPR महोदयानां काले एव एतादृशसदः प्रथमं प्रचालितं। ततः आरभ्य प्रतिवर्षम् अस्माभिः नियतरूपेण इदं सदः प्रचाल्यते, सेमिनार् प्रचाल्यते। तेन बहूनां छात्राणाम् अस्माकं महाविद्यालये छात्राः सन्ति, तेषामपि छात्राणाम् अस्माकमपि अध्यापकप्रभृतीनामपि पत्रं प्रस्तोतुम् अवकाशः लब्धः। पत्राणि प्रस्तुतानि, तैः प्रस्तुतैः पत्रैः फलमपि प्राप्तं विद्यते, बहु फलमपि प्राप्तं विद्यते इति सर्वं प्रत्यक्षं विद्यते। अतः तस्य अवकाशस्य सदुपयोगः कर्तव्यः इति अस्माभिः प्रतिवर्षं प्रयत्यते। तद्वत् तत्र विषयान् यदि पश्यामः, बहुवारं रघुवंशं, कुमारसम्भवं, तद्वत् दशरूप भासनाटकचक्रं, तदनन्तरं तावत् रामायणं, महाभारतं, भागवतं, भगवद्गीता इति प्रायः सर्वान् अपि विषयान् आदाय किञ्च गतवर्षे अस्माभिः शोधप्रविधिमार्गः इति मेथडालजि आधारीकृत्य, शोधमेथडालजि आधारीकृत्य एतत् सदः प्रचालितम्। अस्मिन् वर्षे तावत् स्कन्दपुराणं भवतु इति प्रतिवर्षम् अत्र यः कोऽपि अध्यापकः एतादृशकार्यभारं स्वीकरोति। अस्मिन् वर्षे अस्माकं महाविद्यालयस्य तत्र वैयाकरण अध्यापकः डाक्टर् श्यामसुन्दरमहोदयः, तद्वत् वेदान्त अध्यापकः प्राध्यापकः डाक्टर् रामकृष्णमहोदयः इति द्वाभ्यामयं भारः स्वीकृतः। ताभ्यां तावत् स्कन्दपुराणम् अस्तु, स्कन्दपुराणवैशिष्ट्यम् आधारीकृत्य इदं सदः भवतु इति तैः उक्तं। तदनुरोधेन इदानीं स्कन्दपुराणवैशिष्ट्यम् अस्माभिः स्वीक्रियते। स्कन्दपुराणस्य मुख्यत्वम् आधारीकृत्य तमिळ्नाडुप्रदेशे स्कन्दपुराणस्य अतीव प्रसारः विद्यते। कीदृशप्रसारः इत्युक्ते द्रविडभाषायां कन्दपुराणम् इति सम्पूर्णस्कन्दपुराणं तावत् द्रविडभाषया अनूदितम् इति न, पृथक् पद्यरूपेण अस्ति, महत् काव्यं विद्यते द्रविडभाषायां। तथा स्कन्दपुराणस्य वैशिष्ट्यं विद्यते। तत्र बहूनि स्थलपुराणि स्कन्दपुराणसम्बद्धानि एव सन्ति। इदानीम् एतत् अस्माकं फ्लैयर् दृष्ट्वा तिरुपतितः डाक्टर् सत्यनारायणमहोदयः इति चिन्तये, तैः तत्र उत्कलपीठम् अधिकृत्य स्कन्दपुराणे एव विद्यते इति एकः सन्देशः प्रेषितः। तादृशवैशिष्ट्यं यदि अस्माकं भारतदेशस्य सम्प्रदायः, कलाचारः यदि अस्माभिः अवगन्तव्यः, यतः सर्वेपि ग्रन्थाः केवलं तत्तद्विषयकाः एव सन्ति, परन्तु भारतदेशे विशिष्य तमिळ्नाडुप्रदेशे विद्यमानान् बहून् विषयान् अवलम्ब्य यदि कश्चन ग्रन्थः अस्माभिः स्वीकर्तव्यः, तत्र स्कन्दपुराणम् अतीव मुख्यं स्थानम् आवहति तस्मिन् विषये। अतः तादृशस्कन्दपुराणम् अस्माभिः गृहीतं विद्यते। अतः तत्र ये पत्रं प्रस्तोतुम् आगताः सन्ति, इतर महाविद्यालयेभ्यः प्राध्यापकाः, तेषां समेषां कृते, शोधच्छात्राः, तेषां समेषां कृते स्वागतं सुस्वागतमिति अहं व्याहरामि। विशिष्य इदानीम् अस्माकम् आह्वानम् अङ्गीकृत्य आगताः सन्ति डाक्टर् त्यागराजन् महोदयाः, डाक्टर् RT इति तेषां सङ्केतनाम। RT इत्युक्ते सर्वे जानन्ति। ते अत्यन्तं सरलाः, बहुवारम् अहम् उक्तवान्, अत्यन्तं सरलाः। ममापि MPhil मार्गदर्शकाः ते एव। मया परिभाषेन्दुशेखरे उणादिपरिभाषा इति काचन मुख्यतया स्वीकृता। तत्र ते एव मम मार्गदर्शकाः आसन्। मार्गदर्शने अतीव सारल्यं, छात्राणां हितैषिणः इत्युक्तं। तादृशस्वभावः एवम् अस्ति इति वयम् अवगन्तुं शक्नुमः, परन्तु अस्माकं व्यवहारे तद् आगच्छति वा इत्युक्ते अतीव कठिनमेव। ते सरलाः सन्ति इति बहुवारं वदामः, परन्तु तादृशसारल्यम् अस्माकं भवति वा इत्युक्ते क्लेशः एव। संस्कारः नास्ति, जन्मान्तरसंस्कारः नास्ति इत्येव वक्तव्यम्। एते तद्वत् बहुवारम् उक्तवान् डाक्टर् रामरत्नमहोदयाः, छात्राणां विषये कमपि क्लेशं नैव उत्पादयन्ति। मम विषये यदि अहं परिभाषेन्दुशेखरं लिखित्वा एकवारं प्रदर्शयन्, तदानीं तावत् हस्तेन लेखनमेव कर्तव्यम्। एकवारं प्रदर्शितवान् गृहं गत्वा।
एवं परिष्काराः कर्तव्याः इति एम्फिल् विषये एव PhD न ते उक्तवन्तः। तदनन्तरं सर्वं परिष्कृत्य अहं प्रदर्शितवान्। तदनन्तरं झटिति हस्ताक्षरं कृतवन्तः। तथा सरलाः। मया साकं डाक्टर् रामकृष्णन् इति वज्रमुकुटीविलासचम्पूः इति चिन्तये तत्र मम मित्रं ते कृतवन्तः। ते अत्रैव आगत्य डाक्टर् NVD सर् महोदयानां प्रकोष्ठे एव उपविश्य सायन्तने महाविद्यालयं समाप्य अत्र आगत्य सर्वं ते आङ्ग्लभाषया लिखितवन्तः इति चिन्तये सर्वं परिष्कृत्य एम्फिल् कृते एव एम्फिल् प्रायः कोऽपि न पश्यति, परन्तु तदर्थमेव अत्र आगत्य सर्वं परिष्कृत्य दत्तवन्तः। तादृशसरलाः तत्र एतेषाम् अत्यन्तं प्रसिद्धिः इत्युक्ते तत्र तमिळ्नाडुप्रदेशे संस्कृतभाषायाः तमिळ् तत्र विद्वत्सु वैशिष्ट्यं नास्ति, महत्त्वबुद्धिः नास्ति इति जानीमः। तथापि एतान् आहूय तत्र तमिळ्नाडुप्रदेशे DMK इत्यादि तत्र दलस्थाः ये सन्ति ते सर्वेपि संस्कृतविषये यदि कोऽपि संशयः तर्हि एतान् पृच्छन्ति। तत्र तद्रीत्या विशिष्य ऋतुसंहारः इति चिन्तये पुनः एकवारम् उक्तवान् अहम्। इदानीम् अस्माभिः अपि वाट्सप् द्वारा अस्माभिः दृष्टं स्यात्। इदानीं फ्लड् विद्यते, तत्र कश्चन गजस्य उपरि तावत् व्याघ्रः, तादृशजले मग्नः व्याघ्रः कुत्रापि स्थलं नास्ति इति कृत्वा गजस्य उपरि सः प्रयाणं कुर्वन् दृष्टः। तथा सर्वैः दृष्टः स्यात् इति चिन्तये। तथा ऋतुसंहारे एकं वर्णनम् आगच्छति। तद्वर्णनम् अधिकृत्य भूतपूर्व करुणानिधिः अमात्यः मुख्यमन्त्री सः तावत् कदाचित् लिखितवान्। किं कारणम् इत्युक्ते तदानीं विरुद्धदलाभ्यां मैत्रीं सम्पाद्य चुनाव तत्र तेर्दल् मध्ये तदर्थं स्थितिः सम्पादिता। तदानीं प्रश्नः कृतः कथं वा विरुद्धाभ्यां विरुद्ध किम् एजेण्डा विद्यते, विरुद्धमतिः विद्यते, कथं वा उभाभ्याम् एवं किं सम्भूय एलेक्षन् मध्ये एवं भवद्भिः स्थीयते इति। तदानीं सः उक्तवान् कालिदासस्य एकं वर्णनं विद्यते, यदि किञ्चित् लोकहितं विद्यते अथवा किमपि साधनीयं तादृशमुख्यत्वं विद्यते तर्हि विरोधिनां मध्येपि मैत्रीकरणे क्लेशः दोषः नास्ति इति। तत्र उदाहरणं तावत् सः निर्दिष्टवान्, परन्तु कस्मात् ग्रन्थात् इति सः विस्मृतवान्। तदानीम् RT महोदयानां सकाशादेव तद् ज्ञात्वा निवेदितवान्। कः विषयः इत्युक्ते ऋतुसंहारे ग्रीष्मकालवर्णनम् आगच्छति। ग्रीष्म आतपः तावत् अत्यन्तं क्लेशकरः विद्यते आतपः। तदानीं किं कृतं, कश्चन सर्पः छाया एव न लब्धा, कुत्र छाया इति अन्विष्टे समीपे एकः मयूरः, मयूरस्य अधः किञ्चिदिव छाया आसीत्, तां छायाम् आश्रित्य सर्पः तत्र गतवान् इति। किमर्थं कालिदासः वर्णयति इत्युक्ते तथा आतपः महान् आसीत् इति तदर्थं। तत् तावत् एते स्वीकृत्य ऋतुसंहारे ग्रीष्मकालवर्णने अस्ति इति ते उक्तवन्तः। तथा किमर्थं वदामि इत्युक्ते प्रायः वयं सर्वेपि एकस्मिन् प्रकोष्ठे एव अस्माकं कार्यं विद्यते इति, तथा एव सर्वेपि वयं कार्यं कुर्मः। परन्तु एते तथा न, परितः किं किं चलति, लोकस्य कृते किं किं कर्तव्यम् इति तथा व्यापृताः। इदानीं निवृत्त्यनन्तरमपि प्रायः 15 वर्षेभ्यः पूर्वम् एते निवृत्ताः, परन्तु इदानीमपि यदि पश्यामः लौकिकसंस्कृतक्षेत्रे यदि पश्यामः सर्वत्र RT महोदयाः एव उपस्थिताः भवन्ति, तथा सदा कार्यं कुर्वाणाः सन्ति इति अतीव वैशिष्ट्यं विद्यते एतेषां कृते। तत्र एतान् अधिकृत्य यदि वयं गूगल् मध्ये सर्च् कुर्मः तर्हि बहु प्राप्तं। किञ्चिदेव मया प्रेषितं एतैः, परन्तु बहु प्राप्तं विद्यते। तत् किञ्चित् अस्माकं तत्र संस्कृतरत्न इति एतेषां छात्राणां कृते अहं वदामि, संस्कृतरत्न इति एतेषाम् उपाधिः प्राप्तः विद्यते। ते तावत् प्रेसिडेन्सी महाविद्यालयः इति अत्यन्तं प्रसिद्धः। अस्माकं महाविद्यालयस्य कुप्पुस्वामिशास्त्रिणः एव तत्र विभाग अध्यक्षाः आसन्। यदा MPhil कर्तुम् अहम् एतेषां समीपं गतवान् तदा एते उक्तवन्तः, அவர் சொன்னார், இது காலேஜ் சாதாரண டிபார்ட்மெண்ட் இல்லைப்பா, பெரிய பெரிய மகாமகோபாத்தியாயெல்லாம் இருந்த டிபார்ட்மெண்ட், நீ ஒழுங்காக வரணும் அப்படின்னு அவர் ஞாபகமாக இருக்குது. அப்போ அவள் பேரெல்லாம் சொன்னார். அவர் யாரெல்லாம் இருந்தார், தங்கசுவாமி சார் இருந்தார், எல்லாமே சொன்னார். அப்படிப்பட்ட ஒரு விசிஷ்டமான ஒரு விபாகம் இது அப்படின்னு சொன்னார்.
तथा तत्र हेड् आफ् दि डिपार्ट्मेण्ट् रूपेण आसन् तत्र तदनन्तरं याज्ञवल्क्यसभा इति काचन एते शुक्लयजुर्वेदिनः अतः प्रतिवर्षं याज्ञवल्क्य आराधनं वा तत् प्रतिवर्षं क्रियते एतैः तदर्थं तावत् मन्दिरादिकमपि इदानीं निर्मितं विद्यते सभादिकम् अत्यन्तं सुष्ठु प्रचाल्यते एते तावत् एतैः प्रायः 80 छात्राः एम्फिल् विषये तावत् छात्राणां कृते मार्गदर्शनं कृतं विद्यते 23 PhD छात्राणां कृते एतैः मार्गदर्शनं कृतं विद्यते तदनन्तरं यदि भाषणं यदि पश्यामः सर्वत्र साहित्यविषये वा भवतु व्याकरणविषये वा भवतु अलङ्कार अयं विषयः तावत् मम सम्बद्धः नास्ति इति कदापि एते न वदेयुः कोऽपि विषयः भवतु तद्विषये अन्विष्य स्वयमेव PPT इत्यादिकं स्वयमेव इदानीं पश्यन्तु इन्ट्रोडक्षन् कृते तावत् एतेषां भाषणं तत् सामान्यतया लघु एव भवेत् परन्तु तदर्थमपि PPT सज्जीकृत्य स्वयमेव सज्जीकृत्य आगताः एतत् सर्वं तावत् ये अत्यन्तं वृद्धाः सीनियर्स् सन्ति तेषां कृते एतद् न अपेक्षते तथापि श्रद्धाळवः इति तदर्थम् अहम् एतद् वदामि तथा साहित्यं वा भवतु व्याकरणं वा भवतु न्यायः वा भवतु वेदान्तः सर्वत्र यदि किमपि वक्तव्यं तर्हि तदर्थं सज्जीकृत्य कथने अत्यन्तं निष्णाताः पूर्वमपि एकवारम् अहम् उक्तवान् कारिकाल् मध्ये 2010 मध्ये 10 दिनात्मककार्यक्रमः प्राचलत् तत्र कामसूत्रम् इति एकः विषयः कोऽपि विद्वान् तत् न स्वीकृतवान् परन्तु RT महोदयाः तत् स्वीकृत्य कामसूत्रविषयेपि कस्मिंश्चित् दिने अपराह्ने एतेषाम् अधिवेशनम् आसीत् कारिकाल् सुरकुटी इति विद्यते तदानीम् अग्रहारस्थाः सर्वेपि जनाः आगताः तस्मिन् दिने प्रातःकाले पूर्वदिनेषु वा नैव आसन् एतेषां भाषणं श्रुत्वा अत्यन्तं श्लाघां कृतवन्तः तदनन्तरं पुस्तकानि यदि पश्यामः द्रविडभाषयापि बहूनि पुस्तकानि ये प्रसिद्ध यानि प्रकाशनानि सन्ति प्रकाशकाः ये सन्ति तद्वारा अपि एतेषां पुस्तकानि प्रकाशितानि सन्ति संस्कृतं वा भवतु तमिळ् वा भवतु इंग्लिश् वा भवतु तदनन्तरं मैनुस्क्रिप्ट् विषये अपि मैनुस्क्रिप्ट् ट्रान्स्लेशन् कृतवन्तः ड्रामा ट्रान्स्लेशन् कृतवन्तः क्रिटिकल् एडिशन्स् कृतवन्तः तदनन्तरम् आडियो सीडियो तद्विषयं कोऽपि न प्रविशति विद्वान् तत्र एवं प्रदर्शयति 160 आडियो CDs इति प्रदर्शयति गूगल मल्टिपल DVDs लाइव लेक्चर्स TV रेडियो प्रोग्राम्स ऑनलाइन संस्कृत टीचिंग रोल इन कल्चरल ऑर्गनाइजेशंस एतत् सर्वं गूगल मध्ये प्राप्तं विद्यते तदानीं तावत् इदानीं याज्ञवल्क्यसभायाः प्रेसिडेंट रूपेण सन्ति तदनन्तरं संस्कृत टेक्स्ट बुक कमिटी तद् अतीव यतः तत्र शासकदलेन साकं यदि कोऽपि सम्बन्धः स्यात् तदानीमेव एतत् कार्यं कर्तुं शक्नुवन्ति एतेषां पीरियड् मध्ये एव काले एव +1 +2 मध्ये नूतनतया ततः पूर्वं तावत् नलचरितं रघुवंशः कर्णभारः इत्येवं ग्रन्थाः एव तदानीं सिलेबस् मध्ये आसन् परन्तु एते तावत् नूतनतया ग्रन्थः लेखनीयः इति तदर्थं वैनाथन् महोदयाः तान् सर्वान् अपि सङ्गृह्य एतैः तद् ग्रन्थः प्रकाशितः इदानीमपि अस्ति इति चिन्तये सः तथा कृतवन्तः टेक्स्ट बुक कमिटी मध्ये तमिळ्नाडु मेंबर ऑफ वेरियस रिसर्च कल्चरल बॉडीज प्रमोटिंग संस्कृत कल्चर एंड एजुकेशन इति तत्र अत्यन्तं मग्नाः सन्ति तदनन्तरं तावत् ब्रिड्जिंग क्लासिकल संस्कृत हेरिटेज एंड मॉडर्न टाइम्स इति तथा निर्दिशति गूगल इति प्राचीन संस्कृतिः अथवा संस्कृतं यद्विद्यते तस्य मॉडर्न किं प्रकारः यः विद्यते तयोर्मध्ये तत्र ब्रिड्ज् रूपेण सेतुरूपेण एते सन्ति इति ब्रिड्जिंग क्लासिकल संस्कृत हेरिटेज एंड मॉडर्न टाइम्स मेंटर टू मेनी स्कॉलर्स इति तत् सत्यमेव तत् ये यतः अत्यन्तम् अनुभवः विद्यते यदि कोऽपि क्लेशः तर्हि सर्वेपि एतान् पृच्छन्ति इति इदानीम् अस्माकं वर्खेडि महोदयाः अपि एतैः अत्यन्तं परिचिताः सन्ति लाइफ लांग कमिट्मेंट टू प्रिजर्वेशन एंड डिसेमिनेशन ऑफ इंडियन स्पिरिचुअल नॉलेज इति एतत् सर्वं गूगल मध्ये मया प्राप्तम् इतोपि बहु वक्तव्यं विद्यते तथापि सरलाः सन्ति तदेव अत्र अस्माकं महाविद्यालये एते प्रप्रथमं कार्यं कृतवन्तः एतेषां काले अहम् एवं श्रुतवान् हिस्ट्री ऑफ संस्कृत लिटरेचर फैलालजी इति तद् उभयं विषयत्वेन एतैः भाषाशास्त्रं
तदेव एतैः पाठितम् इति अस्माभिः श्रुतं विद्यते। तथा सरलाः अस्मान् अनुगृहीतुम् इदानीम् आगताः इति पुनः पुनः नमस्कारपूर्वकम् एतेषां स्वागतं सुस्वागतम् इति व्याहरामि। तदनन्तरं तावत् स्कन्दपुराणविषये ये पत्राणि प्रस्तोतुम् आगताः सन्ति सर्वेषां कृते अस्माकम् अध्यापकाः तदनन्तरम् इतरमहाविद्यालयेभ्यः आगताः अस्माकं छात्राः सर्वेषां स्वागतं निवेदयामि। वस्तुतः अयम् अस्माकं सदा एवमेव भवति, समयः तावत् स्वल्पः एव। येनम् अस्मिन् स्वल्पे अपि काले बहु कार्यं कृतवद्भ्याम् आयोजकाभ्यां तत्र मुख्य आयोजकः विद्यते डाक्टर् श्यामसुन्दरमहाभागः, तद्वत् तस्य सहायकः अस्ति अस्माकं रामकृष्णन् महाभागः। उभाभ्यामपि यतः कीदृशक्लेशः इत्युक्ते विश्वविद्यालयस्य परीक्षा प्रचलन्ती अस्ति। यदि एनं समयं त्यजामः अन्यस्मिन् समये अन्या काचन समस्या किञ्चित् कार्यम् आगमिष्यति इति कृत्वा अहमेव इदानीमेव भवतु इति उक्तवान्। 27 मध्ये एव सेमेस्टर् लीव् अनन्तरं महाविद्यालयः उद्घाटितः विद्यते। छात्रः कोऽपि नैव भवेत् इति ताभ्याम् उक्तं, तथापि क्लेशं स्वीकृत्य कार्यं निर्वर्तयन्तु इति मया प्रार्थना कृता। अतः ताभ्यामपि विशेषरूपेण अहं स्वागतं व्याहरामि। किञ्च परह्यः एव अस्माकम् एकं पत्रम् आगतं, तत्र गीताजयन्ती इति भगवद्गीतायाः जयन्तीम् अभिलक्ष्य अस्माभिः कार्यक्रमः गीतापारायणकार्यक्रमः प्रचाल्यते। अस्माकं द्रविडप्रदेशे तावत् तत्र धनुर्मासः एव अस्माभिः स्वीक्रियते। धनुर्मासस्य सौरमानधनुर्मासस्य शुक्ल एकादश्यामेव अनुष्ठीयते। अस्माभिः निर्णीतमपि विद्यते डिसेम्बर् मासस्य 30 तारिकायाम् अस्माभिः एतत् प्रचालनीयं भगवद्गीताकार्यक्रमः पारायणकार्यक्रमः इति। परन्तु परह्यः एकं पत्रम् आगतं, तद्रीत्या अद्य तावत् मार्गशीर्ष शुक्ल एकादशी विद्यते, अद्य एतत् कर्तव्यम् इति अस्माकम् आदेशः आगतः, तदपि निर्वर्तयन्तु इति अहं प्रार्थितवान्। तदनुरोधेन एतद् उपक्रम अस्माकं डाक्टर् आर् त्यागराजन् महोदयानाम् उपक्रमभाषण अनन्तरं तावत् किञ्चिदिव 15 अध्यायस्य पुरुषोत्तमयोगस्य तावत् तत्र उच्चारणं भवति। डाक्टर् रामकृष्णन् महोदयेन उच्चारणं भवति। रामकृष्णन् महोदयेन उच्चारणम् अस्माभिः अनुच्चारणं कर्तव्यं। तादृशरीत्या सोऽपि कार्यक्रमः अत्र अस्माभिः निर्वर्तनीयः इति प्रार्थ्य पुनः सर्वेषां कृते नतिं समर्प्य विरमामि। नमांसि। धन्यवादाः। प्राचार्यैः संगोष्ठ्याः अस्याः आवश्यकताम् अधिकृत्य बहु उक्तम्। इदमपि श्रुतं कैश्चित् उच्यमानं मया श्रुतम्, एतादृशसङ्गोष्ठीप्रचालनेन को लाभः? केवलम् आगत्य केचन प्रस्तावं कुर्वन्ति, तेन ज्ञानवृद्धिर्भवति वा इत्यादि प्रश्नाः भवन्ति इति। परन्तु प्राचार्यैः अत्र एतादृशसङ्गोष्ठ्याः फलं किं, छात्राणां विषये अस्याः आवश्यकता कथमस्ति इत्यादिकम् उक्तं। किञ्च अस्माभिः गृहे एवं स्थीयते चेत् स्कन्दपुराणं स्वीकृत्य वयं पठामो वा? नैव। एतादृश अवसरः यदि अस्ति तदानीमेव वयं पठामः इत्यतः बहूनां स्कन्दपुराणपठन अवकाशः अनया सङ्गोष्ठ्या दीयते इत्यतः अस्याः सङ्गोष्ठ्याः साफल्यम् अस्त्येव इत्युक्तम्। एवं रीत्या बहु विषयनिरूपणपूर्वकं स्वागतभाषणं कृतवद्भ्यः प्राचार्येभ्यः धन्यवादाः। इदानीं मुख्यातिथीनां सम्माननं, तदर्थं प्राचार्यान् सम्प्रार्थये। इदानीं मुख्यातिथिवर्यान् सम्प्रार्थये स्वीयमधुरवचोभिः उद्घाटनभाषणेन अस्मान् अनुगृह्णन्तु इति।
சார் பிபிடி பிரசன்ட் பசங்களா இந்த அந்த ரெண்டு பேரும் மைக் இருக்கு அந்த ஓரம் நீங்கள் எப்படி சார் பேசுறீங்க? ஹேண்ட் மைக் இருக்குல்ல? இருக்கு இங்கே இருக்கே சார் இங்கே இருக்குது சார் சார் இது கூட இது யூஸ் பண்ணலாமா? இல்லை அங்கேயே பண்ணணும் இல்லை சரி ரைட் சௌரியமா கொஞ்சம் இன்னும் கொஞ்சம் இது பண்ணலாம்ப்பா பெருசாக பண்ணலாம் F5 स्लाइड मध्ये F5 Alt 5 ஹலோ யார் வேணா பேனா அந்த பையன் ராமகிருஷ்ணா சார் நீங்கள் பேசி பாருங்க சார் அசாதாரண பேசுகிறேன் அது வரும் இங்க நேரா அப்படியா புரியா வருதா கேட்குறதா இன்னும் வரல பட்டன் स्लाइड मध्ये கலைமகளில் உங்கள் புக்கு உண்டா சார் நம்ம வந்து கொஞ்சம் வானதி பற்றி பண்ணலாம் ஒரு தமிழ் புக்கு கிளம்பி வந்துல கலைமகள் நிறையா இருக்கு அம்மன் பஸ் சார் ஓகே போட்டு ஹலோ லேப்டாப் தேவையா அதில் மைக் இருக்கு ஆமாம் சார் சரி செட் பண்ணி கொடுங்க. இப்படி வச்சு. பின்னாடி வச்சா முன்னாடி பேசி செக் பண்ணுங்க. ஹலோ கேட்குதா நான் வருங்க ஏரியல் யூனிகோடில் போடு PDF இது அப்புறம் நீங்கள் சரி பண்ணி வச்சுங்க நான் பேச ஆரம்பிக்கிறேன் வாணீம் ஜிதசுகவாணீம் அலிகுலவேணீம் பவாம்புதி துரோணீம் வீணா சுகசிசுபாணீம் நதகீர்வாணீம் நமாமி சர்வாணீம் ठीक है ओके स्कंदम स्कंदद्रजम देवं गुहम षण्मुखम अव्ययम देवसेनापतिम वंदे सर्व विघ्न विनाशनम षडाननम
कुङ्कुमरक्तवर्णं महामतिं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरसैन्यनाथं गुहं सदाहं शरणं प्रपद्ये। ओम नमः शिवाय। ओम नमः पार्वतीपतये। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। आदौ नमामि तान् ऋषीन् येभ्यः प्रसूतं ज्ञानं दीप्तं दीपमिव तमसि प्रबोधकरम्। नमामि तत्शिवं यस्मात् उत्पन्नं जगत् येन प्रोतं तपोमयं यत्परं सत्यं सौख्यं शिवं सुन्दरम्। आदरणीयाः प्राध्यापकवर्याः डॉक्टर के विशेषतः डॉक्टर एम अरुणसुन्दरं महोदयाः, प्रधानाचार्यः डॉक्टर के श्यामसुन्दरः महोदयः, समन्वयकः सहप्राध्यापकः व्याकरणविभागस्य डॉक्टर बी रामकृष्णन् महोदयः, सहायप्राध्यापकः अद्वैतवेदान्तविभागस्य, तद्वत् अत्र उपस्थिताः पण्डितप्रकाण्डानि, प्रायः सर्वे वदन्ति पण्डितप्रकाण्डाः इति, प्रकाण्डशब्दस्य नपुंसकलिङ्गत्वात् प्रकाण्डानि इति वक्तव्यम् इति मम मतिः। पण्डितप्रकाण्डानि महोपाध्याय मणिद्राविड् महोदयाः, अत्र उपस्थिताः सूर्यनारायण, सूर्यप्रकाश इत्यादि अन्येषां नाम न स्मरामि। यद्यपि प्राध्यापकाः पत्रपठनार्थम् अत्र आगताः सर्वे शोधकाः, तेषां सर्वेषां कृते त्यागराजमहोदयः तत्र पूर्वं शास्त्र विश्वविद्यालये कार्यं कुर्वन् आसीत्, इदानीं कुत्र अमृता विद्यालये, अमृता महाविद्यालये कार्यं करोति। तेपि आगतवन्तः। तेषां सर्वेषां कृते मम प्रथमनमस्कारान् प्रदर्श्य अद्य अस्माकं भाग्यं यत् अस्यां राष्ट्रीयस्तरीयदिनद्वयव्यापिन्या संस्कृतसङ्गोष्ठ्याम् अस्मिन् अद्वितीये समारोहे उपविष्टाः स्मः। पुराणेषु सर्वेषु स्कन्दपुराणं महत्तमं पुराणं। भूरि कथाभिः, धर्मोपदेशैः, तीर्थमाहात्म्यैः, शैवभक्तेः गाम्भीर्येण उपदेशप्रसादेन च समन्वितं तत् दृश्यते। अस्याः संगोष्ठ्याः विषयः श्री स्कन्दपुराणवैशिष्ट्यं, सर्वतोमुखपरामर्शश्च अस्मान् न केवलं ग्रन्थसमृद्धेः पथं नयति, किन्तु भारतीयचिन्तनपरम्परायाः अमृतरसात्मकान् सूत्रान् अपि प्रकाशयति इति अत्यन्तं हृदयङ्गमः। विद्वत्सभा अनुरूपश्च। संस्कृतम् अस्मद्वाङ्मये न केवलं भाषा, अपि तु धर्मस्य, दर्शनस्य, साहित्यस्य च अन्तःसलिला इति वक्तुं शक्यते। एषा भाषा न केवलं शब्दानां सङ्ग्रहणमात्रं किन्तु भारतीयज्ञानपरम्परायाः
आदिप्रवाह यस्यां परम्परायां ऋषयो मनसा ददर्शुः पुराणकार भावेन बभाषिरे तस्याः परम्परायाः जीवन्तं साक्ष्यम् अयम् अस्माकम् उत्सवः यत्र यत्र संस्कृतस्य ध्वनिः श्रूयते तत्र तत्र शास्त्रगौरवं संस्कृतिसमृद्धिः मानवता मार्गदर्शनं च स्वयमेव प्रस्फुरति श्रीस्कन्दपुराणं यद् आदित्यस्य तेजसा शैवस्य तत्त्वेन भक्तेः सरलतया च सुशोभितम् अस्ति तदेव अद्य अस्मान् अनन्तधारासार ज्ञानप्रवाहस्य मध्ये स्थापयति अस्य ग्रन्थस्य वैशिष्ट्यं परिशीलनं तस्य अन्तर्गूढरहस्यस्य चिन्तनस्य प्रतिपादनम् इति विशिष्यते अत्र स्कन्दपुराणस्य वैशिष्ट्यं त्रिविधं दृश्यते एकं विषयविस्तारस्य वैशिष्ट्यं सर्वेषु पुराणेषु यत् न दृश्यते स्कन्दपुराणं तदपि प्रकाशयति इति विशेषः तीर्थयात्रामार्गाः लोकव्यवस्था पर्वतमाहात्म्यं शिवकथाः कुमारलीलाः तथा ग्रामीणसंस्कृतिवर्णनानि द्वितीयं चेत् शैवतत्त्वस्य वैशिष्ट्यं शिवस्य ज्ञानकार्यकरुणातत्त्वम् अनन्येन रूपेण अत्र प्रस्फुरति एतत् पुराणं शिवशक्तिस्कन्दविष्णुब्रह्मणां समन्वयमपि दर्शयति लोकव्यवहारस्य वैशिष्ट्यम् अत्र केवलम् अध्यात्मं नास्ति मनुष्यजीवनस्य सर्वाङ्गीणविवेचनम् अपि अस्ति संस्काराः दानं धर्मः कर्तव्यपरायणता कार्यकारणसम्बद्धता इत्यादि तदेव कारणं यत् स्कन्दपुराणं शास्त्रसंस्कृतेः विश्वकोशः इव परीक्ष्यते अत्र पर्वतानां पवित्रता तीर्थानां विशुद्धता भक्तेः विश्रब्धता धर्मस्य विश्वसनीयता च एकत्रैव दृश्यते यत्र श्लोकाः पठ्यन्ते तत्र सरितां सलिलसम्भवाः इव प्रत्येकं शब्दं भावयन्ति तत्र कथाः प्रवर्तन्ते तत्र मालती मञ्जरीणामिव मन्दं सुगन्धं पवनं वहति न काचित् दिक् उपेक्ष्यते वयं सर्वतोमुखं विमर्शमेव कुर्मः यतः ज्ञानस्य स्वरूपं प्रकाशः प्रकाशस्य स्वरूपं प्रसारणं प्रसारणस्य स्वरूपं समवायः स्कन्दपुराणम् 18 महापुराणेषु सर्वाधिकविस्तृतं महापुराणम् इति प्रसिद्धं यत्र प्रायः 81,000 श्लोकाः सन्ति इदं स्कन्दस्य अर्थात् कार्तिकेयस्य षण्मुखस्य नाम्ना प्रसिद्धम् यद्यपि एतत् शैवपरम्परायाः प्रधानग्रन्थः तथापि अस्मिन् शिवपार्वत्योः माहात्म्यं तथा विविधानां कथानां विस्तृतं वर्णनं दृश्यते तीर्थमाहात्म्यं विस्तृतवर्णनम् अस्य पुराणस्य विशेषमहत्त्वं भारतस्य विविधप्रदेशेषु स्थितानां पुण्यक्षेत्राणां नदीनां पर्वतानां च कथाः पूजाविषयः तथा तेषां सेवाफलानि सम्यक् रूपेण निरूपितानि सन्ति सामान्यतः स्कन्दपुराणं 7 खण्डेषु केषुचित् परम्परासु 6 संहितासु च विभक्तम् अस्ति खण्डवर्णनं यथावत् सुरक्षितं मागेश्वर वैष्णव ब्रह्म
काशी आवन्त्य नागर प्रभास इति क्रमशः। एवं स्कन्दपुराणं प्राचीनभारतस्य सांस्कृतिक धार्मिकज्ञानस्य विशालं भाण्डारम् एव। यद्यपि अत्र विज्ञान इति आधुनिकपरिभाषा न दृश्यते। एका अत्र पत्रं पठति इति मन्ये वैज्ञानिकविषये। विज्ञानम् इति नास्ति, किन्तु विज्ञानस्य विषयान् तत्र स्वीकर्तुं शक्यते बुद्धिशक्त्या। तथापि प्रकृतिविज्ञान भूगोल खगोल जलविज्ञान पर्यावरण चिकित्सा इत्यादिषु सूक्ष्माः सङ्केताः उपलब्धाः इति सर्वं दर्शयति यत् स्कन्दपुराणे धार्मिकोपदेशः सह वैज्ञानिकप्रकृतिनियमाः अपि रूपकार्थेन निरूपिताः सन्ति. एवरीथिंग इज सिम्बालिकल. எதையும் ஸ்ட்ரெயிட்டாக சொல்லாமல் ஒரு ரூபகமாக சொல்லியிருக்கா. रूपकार्थेन निरूपिता सन्ति. अहं प्रार्थये एतस्मिन् मञ्चे उपविष्टाः, मञ्चे इत्युक्ते तत्र मण्डपे उपविष्टाः, शोधनपत्रं पठितुम् उपविष्टाः तेषां कृते वदामि, सर्वे विद्वांसः शोधकाः अध्येतारश्च परस्परं ज्ञानरसपरिस्पन्देन संस्कृतविद्यायाः विकासाय नवस्य अध्यायस्य आरम्भं कुर्वन्तु इति. एतादृशाः संगोष्ठ्यः न केवलं वाणीविनिमयः अपि तु हृदयसंवादः, चिन्तनसंवादः, परम्परा नवोन्मेषश्च भवन्ति. सर्वतोमुखपरामर्शस्य आवश्यकता अद्य अस्माकं विद्वत्सभायाम् अत्यावश्यकः. शास्त्रं नित्यमेव प्रवहति. प्रवहमानं शास्त्रं नूतनचिन्तनैः एव शोभते. विद्वद्भ्यो मम आशाः, स्कन्दपुराणस्य अध्यायेषु दृश्येषु वैशिष्ट्यलक्षणानि, अनुपपत्तिपरिहाराः, आध्यात्मिकसंवेदना विशदं विवेचयन्तु भवन्तः. तेन वयं परम्परां न बाधामः, अपि तु तामेव नूतनतया अलङ्कुर्मः. एषा मे अनन्तगीर्वाणपरम्परायै अर्पिता हार्दिकी निवेदना. अन्ते अहं सर्वान् अभिनन्द्य हृदयेन आशीर्वदामि यत् अस्माकं सभा सफलतया सौहार्देन सौम्येन वातावरणेन संयुक्ता स्यात्. विद्याविनिमयः, भक्तिः, परमार्थचिन्तनं, शास्त्रसम्भाषणं च अस्याः संगोष्ठ्याः शोभां वर्धयन्तु. न हि ज्ञानेन सदृशं पवित्रमिह विद्यते. तत्स्वयं योगसंसिद्धिः कालेन आत्मनि विन्दति इति गीतायाम् उक्तम्. एतेन ज्ञानमहिम्ना दीप्तं भवतु अस्माकम् एतत् विद्वत्सम्मेलनम् इत्येवम् उक्त्वा अहं हृदयेन परमानन्देन अस्याः संस्कृतसङ्गोष्ठ्याः उद्घाटनम् औपचारिकरूपेण सम्पन्नमिति प्रघोषयामि. भवन्तः सर्वे विचारसङ्गमे, ज्ञानयज्ञे, भक्तिभावे, शास्त्रचर्चायां च सफलतां, सिद्धिं, शान्तिं च प्राप्नुवन्तु. धन्यवादाः. नमो नमः.
धन्यवादाः गुरुवर्यैः मुख्यातिथिभिः तेषाम् उद्घाटनभाषणम् इति निर्दिष्टमस्ति। अतः तैः सम्पूर्णोऽपि स्कन्दपुराणग्रन्थः इदानीम् उद्घाटितः दृश्यते। यतोहि महान् विस्तृतः अस्ति अयं ग्रन्थः, प्रायः महाभारतस्य समीपे अस्ति। 81 श्लोकघटितः अयं ग्रन्थः इति उक्तम्। एवञ्च अस्मिन् विस्तृते ग्रन्थे ये ये विषयाः सन्ति तान् सर्वानपि सङ्गृह्य अत्र उपस्थापितवन्तः। तेषां कृते सनति धन्यवादाः समर्प्यन्ते। इतः परं सङ्गोष्ठीविषयकः कार्यक्रमः अस्ति धन्यवादसमर्पणम् इति। परन्तु तन्मध्ये अत्र केन्द्रीयसंस्कृतविश्वविद्यालयस्य निर्देशानुसारं सङ्गोष्ठीमध्ये तत्र विश्वविद्यालयेन प्रतिवर्षं यूत् फेस्टिवल् युवमहोत्सवः इति प्रचाल्यते। तत्र वलयचतुष्टयेषु विद्यालयान् विभज्य तत्र तत्र स्पर्धाः प्रचाल्यन्ते। तत्र वलयचतुष्टयेषु विद्यालयान् विभज्य तत्र दक्षिणवलये वयं स्मः, अस्माकं विद्यालयः तत्र आगच्छति। प्रतिवर्षं बह्व्यः स्पर्धाः प्रचाल्यन्ते। शरीराभिवृद्ध्यर्थं स्पर्धाः, एवं बुद्धिविकासार्थं काश्चन स्पर्धाः इत्येवं बह्व्यः स्पर्धाः आयोज्यन्ते। तत्र यदा अस्माकं कुलपतयः श्रीनिवासवर्खेडिमहोदयाः कुलपतिपदं प्रति आगतवन्तः, तदारभ्य पूर्वं तु विश्वविद्यालयस्य कैम्पस् रूपेण याः संस्थाः सन्ति तासामेव अत्र भागग्रहणमासीत्। परन्तु एतेषाम् आगमन अनन्तरम् आदर्शमहाविद्यालयानामपि तत्र योजनं कृतम् इत्यतः अस्माकं विद्यालयस्य छात्राणामपि तत्र भागग्रहणार्थम् अवसरः लब्धः अस्ति। तत्र प्रतिवर्षम् अस्माकं विद्यालयः दक्षिणवलये आगच्छति। प्रायः स्पर्धाः गुरुवायूर्परिसरे अथवा शृङ्गेरीपरिसरे प्रचाल्यन्ते। परन्तु अस्मिन् वर्षे नासिक् परिसरे प्रचालिताः स्पर्धाः। तत्र अस्माकं छात्राः 16 छात्राः भागं गृहीतवन्तः। 3 छात्रैः तत्र पारितोषिकमपि प्राप्तमस्ति। तेषां कृते इदानीं पुरस्कारवितरणं प्रमाणपत्रवितरणं च क्रियते। छात्राः अग्रे आगच्छन्तु इति निवेदयामि। तत्र ये भागं गृहीतवन्तः ते सर्वेपि अग्रे आगच्छन्तु, वितरणं कुर्वन्तु इति मुख्यातिथिवर्यान् सम्प्रार्थये। யூத் ஃபெஸ்டிவல் இந்த அத்லெட்டிக்ஸு ஸ்போர்ட்ஸு இதெல்லாம் சேர்த்த மாதிரி ஒரு 3-4 வருஷமாக நடந்துட்டுருக்கு. அது முடிச்சுட்டா நீங்கள் வந்து இதில் கொடுங்க அப்படின்ட்டா கையில் கொடுக்க அவார்டு பசங்களுக்கும் ஒரு திருப்தியாக இருக்கும். शिवभरणिः अस्ति वा? नास्ति। तत्र कन्दुकक्षेपणम् इत्यस्यां स्पर्धायाम् अस्माकं छात्रः शिवभरणिः, तेन तृतीयपुरस्कारः प्राप्तः। सः कार्यान्तरवशात् नागतः। एवं चतुरङ्गक्रीडा चेस्, तत्र प्रथमपुरस्कारं गोल्ड् मेडलिस्ट् अस्ति अस्माकम् आकाशसेन्दिलः। पश्यन्तु, केन्द्रीयविश्वविद्यालयसंस्थासु
तत्र छात्राणाम् अभ्यासप्रदानार्थं पृथक् डिपार्ट्मेण्ट् एव भवति, परन्तु अस्माकं तादृशं किमपि नास्ति। तथापि अस्माकं छात्राः पुरस्कारं जितवन्तः इत्यतः ते अभिनन्दनार्हाः। प्रथमपुरस्कारं प्राप्तवान् आकाश् सेन्दिल्। अनन्तरं संस्कृतवार्तालेखनस्पर्धा, तत्र तृतीयपुरस्कारं प्राप्तवान् श्याम अरविन्दः। नास्ति। एवं त्रयः पुरस्काराः। इतः परं तत्र ये भागं गृहीतवन्तः तेषां कृते भागग्रहणार्थं प्रमाणपत्रं दीयते। कार्तिकराजा नास्ति, क स्वामिनाथः, ऐ नागमणिः, गोसखः, मो राजा नास्ति, बालसुब्रह्मण्यः, प्रसन्नशोणाद्रिः, आकाश् सेन्दिल्, आकाशः, श्यामारविन्दः, सर्वेश्वरः, शिवभरणिः नास्ति, अरुणप्रसादः, सन्तोषः, सिद्धेश्वरः, गुहाचलम्। एवं 16 छात्राः तथा मार्गदर्शकरूपेण 2 अध्यापकौ, तत्र मनीष् कुमारः एकः, अनन्तरं डॉक्टर के श्यामसुन्दरः। धन्यवादाः। इतः परं गीताजयन्ती कार्यक्रमः, तत्र उच्चारण अनुच्चारणरूपेण 15 अध्यायस्य इदानीं पारायणं क्रियते। केन्द्रीयसंस्कृतविश्वविद्यालयस्य निर्देशानुसारं। तदनन्तरं धन्यवादभाषणं, प्रथमसत्रस्य प्रारम्भः। சார் ஒரு மைக் கொடு, அந்த ஓரம் வச்சுரு, இதெல்லாம் ஓரம் சொல்லுங்க. மார்கழி சுக்லபக்ஷ ஏகாதசி சொல்லலாம். நீங்கள் சொல்லணும், நீங்கள் சொல்லுங்கள், நீங்கள் சொல்லலாம். अस्माकम् अद्वैतवेदान्तविभागस्य आचार्याः वै रामकृष्णन् महोदयाः इदानीं ते उच्चारणं कुर्वन्ति, वयं सर्वेपि अनुच्चारणं कुर्मः। श्रीगुरुभ्यो नमः। मार्गशीर्ष शुक्ल एकादशी श्रीमद्भगवद्गीता जयन्ती 1/12/2025 सोमवासरः। आयोजकः श्री वी कृष्णस्वामी अय्यर संस्कृत एजुकेशन ट्रस्ट मद्रपुरी संस्कृत महाविद्यालयः एंड SSV पाठशाला चेन्नई केंद्रीय संस्कृत विश्वविद्यालय द्वारा अनुदानितः श्रीमद्भगवद्गीतायाः 15 अध्यायस्य पुरुषोत्तमयोगस्य उच्चारणानुच्चारणरूपः जपयज्ञः प्रारभ्यते। श्रीगुरुभ्यो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः
अधश्च मूलान्यनुसन्ततानि अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा सङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी तः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसञ्जैः संज्ञैः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् गच्छन्त्यमूढाः पदमव्ययं तत् ममैवांशो जीवलोके जीवभूतः सनातन न तद्भासयते सूर्यो न शशाङ्को न पावकः तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मयैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितम् उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः मूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः तन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलम् यदा विद्यगतं तेजः जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा रामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः
सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च स्वामिनो पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतिथः पुरुषोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः हरिः ओम् धन्यवादः एतादृश अवकाशं कल्पितवद्भ्यः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिवर्येभ्यः डॉक्टर श्रीनिवास वर्खेडी महोदयेभ्यः कुलसचिवेभ्यः मुरलीकृष्णमहोदयेभ्यः अस्माकम् आदर्शसंस्कृतमहाविद्यालयस्य तत्र कार्यभर्तृभ्यः कुलदीपमहोदयेभ्यः अन्येभ्यश्च धन्यवादान् निवेदयामः। अस्माकं सर्वेषां छात्राणां कृते इतर विदुषाम् अतिथीनां च कृते वयं निवेदयामः। अस्माभिः अस्य मासस्य 30 तारिकायाम् अस्माकं वैकुण्ठ एकादशी इति आचर्यते। तत्र धनुर्मासस्य शुक्ल एकादशी। तस्मिन् दिने अस्माभिः प्रायः वर्षत्रयं गीतामृतम् इति नाम्ना गीताजपयज्ञः उच्चारण अनुच्चारणकार्यक्रमः इति एकस्मिन् सम्पूर्णदिने अस्माभिः प्रचाल्यते। सः कार्यक्रमः प्रातः 9:30 सायङ्काले प्रायः 4:30 सः कार्यक्रमः अस्माभिः प्रचाल्यते। तत्र द्वाभ्यां विद्वद्भ्यां तयोः मध्ये अन्यतरेण गीतायाः उच्चारणं भवति। सर्वैः सामाजिकैः अनुच्चारणं क्रियते। तदनन्तरम् एकेन विदुषा तस्य अध्यायस्य द्रविडभाषया अर्थः उच्यते। एवं रीत्या सः कार्यक्रमः एतावत्पर्यन्तं प्रचालितः। तन्मध्येपि भगवद्गीतायाः स्पर्धा अपि स्कूल् छात्राणां कृते स्पर्धा अपि अस्माभिः प्रचालिता। परन्तु अस्मिन् वर्षे तावत् विद्यालये कृते स्पर्धा पृथक् प्रचालिता। तेषां सौकर्यार्थं तेषां यदि एकादश्यां चाल्यते तर्हि तेषाम् अन्वय असौकर्यं विद्यते इति प्रार्थना कृता। अतः स्पर्धा तावत् चालिता।
अस्य मासस्य 30 तारिकायाम् अयं गीतामृतं कार्यक्रमः प्रचाल्यते। आगामिवर्षादारभ्य प्रायः तस्य परिवर्तनं कर्तव्यमिति अहं चिन्तये। अतः अस्मिन् वर्षे एवमेव भविष्यति। सर्वेपि छात्राः अन्ये वा ये अतिथयः सन्ति तेपि सर्वे अत्र आगत्य सम्पूर्णदिने अत्रैव तिष्ठन्तु इति प्रार्थये। तदर्थं तावत् एकादशी इति कृत्वा विशेष व्यवस्था अपि अस्माभिः कल्पिता विद्यते। अतः तत्सर्वं भवन्तः सर्वेपि स्वीकुर्वन्तु। तस्मिन् दिने एवं गीतायाः उच्चारणं तदनन्तरम् अर्थवेदनमपि कुर्वन्तु इति प्रार्थये। इदानीम् अस्य कार्यक्रमस्य धन्यवादभाषणं भविष्यति। श्रीगुरुभ्यो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। असकृत् अयं श्लोकः अस्माकं प्राक्तन सेक्रेटरी महोदयैः उच्यमानः आसीत्, माधवन् महोदयैः। तत्र कृष्णं वन्दे जगद्गुरुम् इति श्रीकृष्णः जगद्गुरुत्वेन आराध्यते। तद्वत् मुरुगपेरुमान् शिवपेरुमानुक्कु तत्वोपदेशं पण्णिनदाः प्रसिद्धं। अतः एवं जगद्गुरुत्वेन प्रसिद्धयोः द्वयोः देवयोः स्मरणम् आराधनम् अद्य सम्पन्नम्। अस्माभिः पूर्वचिन्तितं नासीत् इदं, तथापि अत्र दैवानुग्रहः अस्ति इति सूच्यते अनेन। अद्य अयं कार्यक्रमः एवम् अस्माभिः चिन्तितः अस्ति। तदर्थम् आध्यक्षं वोढुं भवद्भिः आगन्तव्यम् इति यदा अस्माभिः मुख्यातिथयः अस्माकं गुरवः सम्प्रार्थिताः झटिति ते इयम् अस्माकं कलाशाला अवश्यम् आगमिष्यामि इति अस्मासु वात्सल्येन झटिति अङ्गीकृतवन्तः। यथा प्राचार्यैः उक्तं एम्फिल् कार्यक्रमे तेषां मार्गदर्शकत्वेन एते एव आसन् इति। तद्वत् मयापि एतेषां सकाशे एव अधीतं, MA कृतं। तदनन्तरं एम्फिल् तत्रापि मार्गदर्शकाः एते एव आसन्। एवं PhD कार्यक्रमः बहुकालं कृतः मया, परन्तु तत्सर्वं सोढ्वा तत्र बहु साहाय्यं कृतम् एतैः। मार्गदर्शकाः इत्युक्ते केवलं तत्र PhD इत्यादि कार्यक्रमेषु मार्गदर्शकाः इति न, अस्माकं जीवनेपि मार्गदर्शकाः एव भवन्ति एते। तैः साकं यदि अस्माभिः भाषणं क्रियते तर्हि अस्माकम् आत्मविश्वासः धैर्यं च अभिवृद्धं भवति। यदा कोऽपि क्लेशः अस्ति चेत् तेषां सकाशे गत्वा यदि निवेदयामः, எதுக்கு பயப்படுற, என்ன தலையாசை விட போகிறோம், நீ பண்ண வேண்டிய வேலையை நீ பண்ண, தப்பு பண்ணலையே, திருடலையே, एवं धैर्यवर्धनं कुर्वन्ति। अतः एवं सर्वेषु विषयेषु तेषां प्रवेशः अस्ति, सधैर्यं तत्र प्रवर्तन्ते। अतः ते सर्वत्र मार्गदर्शकाः एव भवन्ति। तादृशाः ते अस्मासु विद्यमानवात्सल्यवशात् अस्मिन् वृष्टिकालेपि तेषां वयः अपि अविगणय्य, कष्टमपि अविगणय्य अस्मासु वात्सल्येन अत्र समागत्य उद्घाटनभाषणेन पुरस्कारवितरणादिना च अस्मान् अनुगृहीतवन्तः। तेभ्यः सप्रणति धन्यवादाः, हार्दाः धन्यवादाः निवेद्यन्ते। तथा अस्माकं गुरुचरणाः प्राचार्याः अक्षराभ्यासात् तेषां सकाशे एव मया व्याकरणम् अधीतं। तेपि तादृशाः मार्गदर्शकाः एव। तेषां पाठनवैविध्यं दृष्ट्वा एव मया व्याकरणशास्त्राध्ययनं कर्तव्यमिति निश्चितं। तादृशी अस्ति तेषां पाठनशैली। एवं
तदा तदा एतादृशकार्यक्रमेषु कथं कर्तव्यतामूढान् अस्मान् इति कर्तव्यताम् उपदिश्य अनुगृह्णन्ति ते सर्वदा उत्साहवर्धकाः संस्थायाः अस्याः अभिवृद्धिमेव चिन्तयन्तः सन्ति। ते अद्य आगत्य स्वागतभाषणेन एवम् एतादृशकार्यक्रमस्य निर्वहणेन च अस्मान् उपकृतवन्तः। तेभ्यः अपि सप्रणति धन्यवादाः समर्प्यन्ते। एवम् अस्माकं गुरुचरणाः द्राविडशास्त्रिमहोदयाः तेपि अत्र आगत्य अस्मान् अनुगृहीतवन्तः। एवम् अन्येपि साहित्य अध्यापकाः उमापतिमहोदयाः सुरेशमहोदयाः आङ्ग्लाध्यापिका विशालं महोदयाः एवम् अन्येपि विद्वांसः अत्र अन्यकलाशालाभ्यः एवं छात्राः सर्वेपि अत्र उपस्थिताः। वक्ता श्रोता च दुर्लभः इति उच्यते, अतः अत्र दौर्लभ्यमस्ति, तथापि भवद्भिः तन् निवारितम् इत्यतः समेभ्यः हार्दं धन्यवादं व्याहरामि। तत्रापि छात्रैः बहुविधः उपकारः कृतः। विशिष्य अत्र सिद्धेश्वरः अत्र किं पत्रिकानिर्माणं डिसैन् एवं सर्टिफिकेट् डिसैनिङ्ग् सर्वं तेनैव अत्र कृतम्। अतः विशिष्य सिद्धेश्वरस्य कृते धन्यवादाः। एवम् अन्येपि छात्राः बहुधा उपकारं कृतवन्तः। शिवनारायणः एवं सेल्वसुब्रह्मण्यः एवम् अन्यापि छात्रा सर्टिफिकेट् लेखनं तया कृतं। तस्य ज्योत्स्ना इति परिमलज्योत्स्ना एवं बहुविधः उपकारः छात्रैः कृतः। एवं कार्यालयीयाः गणपतिसुब्रह्मण्यं महोदयाः श्रीनिवासन् विनायक् एवं बहुभिः उपकारः कृतः। सर्वेभ्योऽपि हृत्पूर्वकं धन्यवादान् समर्प्य विरमामि। धन्यवादः। इदानीं शान्तिपाठः। शान्तिपाठेन सह अयं कार्यक्रमः सुसम्पन्नो भवति। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।